श्री श्रीनिवासो विजयते। आदित्य पुराणांतर्गत श्री वेंकटेश माहात्म्यम प्रथमोऽध्यायः। श्री शौनकादय ऊचुः श्री वेंकटेश माहात्म्यम श्रीनिवास प्रसादतः श्रीप्रदं सर्वदा सूत दयया प्रोक्तवानसि। इतः परं श्रीनिवासः श्रीपतिः सर्वशोहिनः कथं प्रीतो भवेत् सद्यो ह्यभीष्टानि प्रवर्षयेत् तद्वदस्व कृपापूर्ण वेंकटेश कथामृतम्। भगवन् सर्वतत्त्वज्ञ दयापात्रं वयं तव। श्रीसूत उवाच शृणुध्वं मुनयो दिव्यं सावधानतया त्विदं। यथा पृष्टं तथैवाहं वक्ष्यामि वचनं शुभं। वेंकटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन। वेंकटेशसमो देवो न भूतो न भविष्यति। अद्भुतं चास्य चरितं वर्णितुं केन शक्यते। तथापि तारकं सर्वपापघ्नं पुण्यवर्धनं सुविचित्रमपूर्वार्थं देवर्ष्यादिभिरादृतं। लोकोत्तरं महाश्चर्यं वक्ष्ये सर्वार्थसिद्धिदम्। शेषाचले यन्माहात्म्यम् अन्यक्षेत्रेण तत्क्वचित्। तद्गतश्रीनिवासस्य महिमा नान्यगः शुभः। वेदेषु च पुराणेषु वेंकटेशकथामृतं वर्णितं चेतिहासेषु भारताद्यागमेषु च। मनोहरं तु संश्राव्यम् इहामुत्रेष्टदायकम्। ज्ञानप्रदं विशेषेण महदैश्वर्यकारणम्। वैराग्यभक्तिसत्त्वादि प्रदेन्द्रियवशप्रदम्। वेंकटाद्रौ शुचिक्षेत्रे शुचिदोषो न विद्यते। तस्माद्वेंकटनाथस्य नैवेद्यं ग्राह्यमुत्तमम्। तेन क्षेमं प्रजानां हि विपरीते विपर्ययः। कर्ता हि सृष्टिस्थिति संयमादेर्धर्ता रजः सत्त्वतमांस्य नर्हः। अनाद्यनन्तो वचसा निरुक्तः सदाश्रयो देववरो वरेण्यः। नित्यं ब्रह्मा शिवः शेष गरुडेन्द्रादयो मराः। पूजयन्ति महाभक्त्या वेंकटेशं श्रिया सह। चराचर गुरुर्देवः सर्वसाक्षी महेश्वरः। जप्यस्तप्योर्चनीयश्च स्मर्यो ध्येयोऽखिलैरपि। तन्मनास्तद्गतप्राणो भक्त्या तन्नाम संस्मरेत्। गोदानान्यश्वमेधाद्याः कन्यादानान्यसङ्ख्यया। असङ्ख्यमेरुसौवर्णदानान्यन्यान्यनेकशः। तन्नाम स्मृत्य तुल्यानि माहात्म्यं किमुताद्भुतम्। इति शेषेण कथितं कपिलाय महात्मने। कपिलाख्यमहायोगी सकाशात्तु मया श्रुतं। तदुक्तं भवतामद्य सद्यः प्रीतिकरं हरेः। अतो वो मङ्गलार्थं च शृणुध्वं यन्मयोच्यते। श्रीवेङ्कटेशयात्रार्थं गच्छध्वं सुदृढव्रताः। विष्णुसंदर्शनं कृत्वा भक्तिमन्तो जितेन्द्रियाः। स्तोत्रं कुरुध्वं बहुधा भगवद्गुणवर्णनैः। स्वगुणोत्कर्षविज्ञानात्
यथा प्रीतिर्निजे हरेः न तादृशी प्रीतिरस्ति ह्यज्ञानादन्यथा मतौ। भक्त्या स्तोत्रेण सन्तुष्टः सर्वेष्टानि प्रवर्षति। भक्तिस्तोत्रादिहीनेषु दयापाङ्गो न सर्वथा। अत्र वः कथयामीष्टमितिहासं पुरातनम्। यस्य स्मरणमात्रेण भक्तिर्विष्णुपदाम्बुजे। वायुशिष्यो देवशर्मा विष्णुभक्तो जितेन्द्रियः। तपस्वी बहुनिष्ठावान् सर्वदा विष्णुचिन्तने। ममताहङ्कारवर्ज्यो विषयेषु विरागवान्। षट्शत्रुविजयी शान्तः षट्तरङ्गसुभङ्गकृत्। कुटुम्बे न मनःकारी दारिद्र्यात् पीडितोऽपि च। भार्यया प्रार्थितो नित्यं दारिद्र्यापगमेच्छया। भो नाथ हे पते स्वामिन् प्रसीद करुणाकर। क्षुधया पीडिता बालास्तव पुत्राश्च केवलं। न शक्ताहमरण्येषु कन्दमूलार्जनादिषु। रक्षको मम नान्योऽस्ति शिशूनां पालनेऽपि च। कृपां कुरुष्व शिशुषु विज्ञापनमिदं शृणु। कुलस्वामीष्टदेवो नो जगद्रक्षणदीक्षितः। शरणागतसन्त्राणः श्रीनिवासः सतां गतिः। पालको हि बहूनां च भक्तानां भक्तवत्सलः। तल्लक्ष्मीपतिपादाब्जं गत्वा तत्प्रार्थनां कुरु। तेन प्रीतो भवेत् सद्यः ततोऽस्मज्जीवनं भवेत्। प्रसीदत्वं दयासिन्धो दयां कुरु इति दैन्येन महता प्रार्थितो हर्निशं तया। न स्वीचकार तद्वाक्यं तपो विघ्नभयात्तदा। दिष्ट्या चादृष्टपाकेन तद्गुरुर्वायुरागमत्। पतिव्रतायां शिशुषु प्रसन्नः करुणानिधिः। तपोवसाने सम्प्राप्तं स्वगुरुं जगतां गुरुं। दृष्ट्वा मुदा देवशर्मा सहसोत्थाय चादरात्। साष्टाङ्गं तं प्रणम्याथ बद्धाञ्जलिपुटोऽभवत्। ततो वायुः प्राह शिष्यं मधुरं वचनं हितम्। श्रीमद्वेङ्कटनाथस्य यात्रार्थं गच्छमाचिरम्। तेनेहामुत्र तेऽभीष्टसिद्धिर्भवति नान्यथा। लक्ष्मीपतेर्दयासिन्धोः ब्रह्मादिवरदायिनः। यात्रायां मास्तु सन्देहः शीघ्रं गच्छ सुभक्तिमन्। इति देवाद्युत्तमेन गुरुणा वायुनेरितः। मुहुर्मुहुर्बोधितोऽथ विष्णुयात्रा महादरः। गुरूक्तमर्थं जग्राह गुरुवाक्ये सदा रतः। गुरूपदेशो बलवान् गुरोराज्ञां न लङ्घयेत्। इत्यर्थमनुसन्धाय प्रतस्थे शेषपर्वतम्। तत्र श्रीवेङ्कटेशस्य संदर्शनमहादरः। आनन्दज्ञानदं विष्णुम् आनन्दमयनामकम्। आनन्देन ददर्शाथ आनन्दनिलयालये। विहरन्तं श्रीधराभ्यां नानालीलाविलासिनं। भक्तदर्शनमात्रेण प्रसन्नं मन्दहासिनं। श्रीवेङ्कटेशं संदृष्ट्वा भक्त्या चक्रेथ संस्तुतिम्।
अथ देवशर्म कृता स्तुतिः। देवशर्मोवाच दयानिधे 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 नमो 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 नमः। श्रीपद्मनाभ पद्मेश पद्मजेशेन्द्रवन्दिता पद्ममालिन् पद्मनेत्र पद्माभयदरारिभृत् पद्मपाणे पद्मपाद सर्वहृत्पद्मसंस्थिता त्वत्पादपद्मयुगलं प्रणमाम्यतिसुन्दरम्। त्वत्पादपद्ममाहात्म्यम् अप्यनन्तं त्रिविक्रमम्। यत्कनिष्ठाङ्गुलिनखमण्यग्रगुणसङ्गतान् अनन्तान् सुविशेषांश्च पश्यन्ति श्रीर्निरन्तरम्। स्तोतु कामाक्षीणदीक्षा हर्षादाश्चर्यसागरे गहने गाहमानाभूदनन्तश्रुत्यगोचरे त्वयोपदिष्टो यः पुत्रवात्सल्याच्चतुराननः त्वद्गुणानां च गणनात् आनन्दमतुलं भजन् नाद्यापि विररामासौ गणनाद्देवराडपि सहस्रवदनः शेषो शेषवेदार्थकोविदः नाहं जाने इति ब्रूते यन्नखाग्र्याग्रवैभवम् अनन्तवेदाः भाषन्ते ह्यन्योन्यं प्रविचार्य च एकैकस्मिन्नधिकारे नियुक्ताः एकैकशो ब्रह्मपूर्वाश्च विष्णोः सर्वे देवाः स्वाधिकारे नियुक्ताः सत्यादिलोकेषु यथाक्रमेण भुञ्जन्ति चेष्टानि महादरेण भजन्ति शेषाचलगं रमेशम् वयं त्वनन्ता हरिणा नियुक्ता वेदाः स्तुतौ स्वस्य गुणानुभावम् गुणास्त्वनन्ताः परमात्मनो यत् पदो नखाग्रस्थगुणैकदेशम् स्तुतौ मिलित्वा वयमप्यशक्ताः वेदास्त्वनन्ता जनितास्तदर्थम् एवं सुनिश्चित्य गुणैकदेशमाहात्म्यमेते त्वविजानमानाः उपक्रान्तास्तोतुमथो गुणैकदेशोऽप्यनन्तात्मतयाभिवृद्धः तं वीक्ष्यतेऽन्योन्यमथोचुरेकं गुणं वदामो विसृजामशेषान् आरेभिरे पूर्ववदेव तेऽपि गुणाह्यनन्ताः फलदास्त्वानृताश्च गुणैः समन्तात् शुभदैरनन्तैः प्रत्येकशः किरणानीव पूष्णः विदिक्षु दिक्षूर्ध्वमथश्च देवाः दृष्ट्वा गुणानद्भुतानित्यवोचन् द्रष्टुं श्रोतुं कीर्तितुं वापि बोद्धुम् अशक्यं नः किमुतस्तोतुमेतान् अस्मानतीतान् वयमल्पसाराः किं वर्णयामोलमलं प्रशंसया इत्युक्तवन्तः स्वमनोऽनुसारात् गुणानेतान् वर्णयामासुरञ्जसा तथापि ते पादनखाग्रगेषु गुणेष्वनं तेषु विभाजितस्य गुणैकदेशस्य गुणैकदेशः प्रवर्णितोऽंशा बहवो न वर्णिताः एवं रमाजाहि पवेदमुख्याः शक्तानासन् वर्णने त्वद्गुणानाम् यत्समस्तगुणान् विष्णोः वर्णने शक्तिवर्जिताः अनन्तवेदास्तद्भूमन् गुणमाहात्म्यमीदृशम् इति प्रथमोऽध्यायः।
अथ श्री श्रीनिवास दिव्यमंगल विग्रह सौंदर्यादि वर्णनम्। देवशर्मोवाच इतोऽप्यथ त्वत्पादाब्जगत सौन्दर्यमद्भुतम् स्वामिंस्त्वया प्रेरितश्चेत् यथा मत्यनुवादये। वक्षस्थापि रमादेवी तव पादाम्बुजे स्थितम् सौन्दर्यमद्भुतं दृष्ट्वा सुन्दरी मोहिताभवत्। विस्मिता द्रष्टुकामाद्धि स्वस्य नेत्रद्वयेन वै अशक्यं दर्शनं मत्वा त्रिरूपा चाभवत्तदा। हर्षात् श्रीरूपिणी वामे भूरूपा दक्षिणे स्थिता दुर्गारूपाग्रभागस्था त्रिरूपा नेत्रषट्कतः। पश्यन्त्यनन्यमनसा सौन्दर्याख्यरसायनम् पिबन्तप्यन्वहं नापि निवृत्ता तृष्णयाधुना। श्रीसुन्दरः श्रीनिवास नाभिस्थश्चतुराननः तव पादाम्बुजे रम्ये सौन्दर्ये लग्नमानसः। अष्टनेत्र्यादिवारात्रं पश्यन् सौन्दर्यमद्भुतम् नालं नेत्राष्टकमिति बहुरूपी तदाभवत्। कण्ठे च कौस्तुभं नाभौ वैकुण्ठादित्रिधामसु सत्यलोके च मेर्वादौ सर्वत्र चतुराननः। ततः पादाब्जसौन्दर्य रसं चामृतधिक्करम् प्रीत्या पातु महोरात्रम् आस्वाद्य सुखभोगिनः। तृष्णाशान्ताधुना नापि पादसौन्दर्यमीदृशम् शय्यासनातपत्रादिरूपी त्वत्पादसेवकः। शेषो बहुसहस्राक्षः सदान्तस्थोऽप्यचिन्तयत्। अस्मत्स्वाम्यङ्घ्रिसौन्दर्यं विचित्रं सुमनोहरम् अदृष्टश्रुतपूर्वं च महागाढं विलक्षणम् सुलक्षणं च सन्दृश्यं जगन्मोहनमोहकम्। बहूनि मम नेत्राणि समीपे सर्वदा हरेः वासश्चेष प्रसादेन त्वेवं भाग्यमभून्मम। इति सम्भ्रमसंयुक्तः सर्वदातिप्रियो हरेः नेत्रैर्बहुसहस्रैश्च लक्ष्मीपतिपदाम्बुजे। असमं चित्रसौन्दर्यं दृष्ट्वा दृष्ट्वा पुनः पुनः महानन्दाम्बुधौ मग्ना एवं मेने फणितदा। वसाम्यहं सदैवात्र पादमूले च मत्पतेः वैकुण्ठं वा न गच्छामि त्यक्त्वा विष्णुपदाम्बुजे। यस्त्वानन्दो भवेन्नित्यं पादसौन्दर्यदर्शनात् वैकुण्ठ ईदृशानन्दः कैवल्येऽपि न विद्यते। पाताळमात्रं गन्तव्यं पादमूलं यतो हरेः न स्थास्यामि क्षणमपि यत्सौन्दर्यामृतं विना। इति निश्चित्य नागेन्द्रः पादसौन्दर्यमोहितः यत्र यत्रेन्दिरेशस्य पादमूलं प्रवर्तते तत्र तत्र सदा पादसौन्दर्यामृतपाय्यभूत्। अधा चिन्तयदेवं हि शङ्करो लोकशङ्करः शेषस्य किमहो भाग्यं शेषागेशप्रसादजम्। बहुनेत्राणि त्वत्पादसौन्दर्यामृतसेवनम् एतद्वयं दुर्लभं मे त्रिनेत्रत्वादहो बत। भावि जन्मनि शेषत्वप्राप्त्यर्थं वा महत्तपः करोमीत्यतिवैराग्यात्
शम्भुः कैलासगोऽभवत् श्रीवेङ्कटेशेन्दिरेश जिष्णुस्तव मुखाम्बुजात् जातः सहस्रनयनोऽप्येवं तव पदाम्बुजे अदृश्याश्चर्यसौन्दर्यं सम्पश्यन्नप्यहर्निशम् इत्यचिन्तयदत्यन्तं पादसौन्दर्यमोहितः अमृतस्य पुरापाने मेनाभूदीदृशं सुखम् सौन्दर्यमतिसामीप्य दोषात् सम्यक् न दृश्यते इतोऽप्यतिशयानन्दः किञ्चिद्व्यवहिते भवेत् अन्तःस्वर्गस्थो निमिषस्तावन्नेत्रैरहर्निशम् वीक्ष्ये यावदलं बुद्धिः ततो मत्स्थानमाव्रजे इति स्वर्गगतस्यापि यावन्नेत्रैः श्रियः पते त्वत्तेजः पुञ्जपादाब्ज सौन्दर्यामृतपायिनः तृष्णा शान्ताधुनानापि तस्मात् स्वर्गे स्थिरा स्थितिः श्रीशते पादसौन्दर्यं लेखानां महतामपि यद्येवं दुर्लभमभूत् इतरेषां तु का कथा विष्णो ते पादरेखाणां माहात्म्यं लोकपावनं विज्ञापनं करिष्यामि ह्यपराधं क्षमस्व मे पादमाहात्म्यश्रोतॄणां भक्तानां भक्तवत्सला महाज्ञानतमो भित्त्वा कृत्वा ज्ञानप्रकाशनम् त्वन्मार्गदर्शनार्थाय चक्ररेखां पदे धरः पादमाहात्म्यमन्त्रूणां साङ्गवेदचतुष्टयम् इतिहासपुराणानि मन्त्रोपनिषदात्मकाः सर्वविद्या ददामीति दररेखां पदे धरः पादमाहात्म्यध्यातॄणाम् उपद्रवकरान् खलान् दैत्यरक्षः पिशाचादीन् कूष्माण्डब्रह्मराक्षसान् सञ्चूर्णयामीति हरे गदारेखां पदे धरः पादमाहात्म्यवक्तॄणाम् उत्तमे मन्दिरे सदा पद्मया भार्यया साकं पद्मजेन सुतेन च कुटुम्बी पद्मनाभोऽहं वसामीत्येव सूचयन् पद्मरेखां पादपद्मे पद्मेशत्वं धरं नसि विरजामानससरो धनुष्कोटिमहाघहृत् गङ्गादिसर्वतीर्थानि त्वत्पादाब्जे वसन्ति सहस्रपत्रपूर्वाणि जायन्ते तेषु नित्यशः इति सूचयितुं पादे पद्मरेखां धरन्नसि पद्माहृत्पद्मसंस्थापि पादपद्मस्य मूलगा पश्यन्ति नेत्रपद्माभ्यां त्वत्सौन्दर्यमलौकिकम् ध्यायन्ति च स्वहृत्पद्मे त्वन्माहात्म्यं श्रुतिरितम् भजन्ति करपद्माभ्यां स्वाङ्केऽर्चनकरी सदा इति सूचयितुं पादे पद्मरेखां धरन्नसि पादपङ्कजमाहात्म्यं लिखित्वैव स्वहस्ततः दातॄणां वैष्णवाग्र्येभ्यो महाघौघाद्रिभेदनं करोमीति ज्ञापनाय वज्ररेखां पदे धरः माहात्म्यमर्चकानां तु गजान् कामादिसंज्ञितान् अदम्यान् दमयामीति ह्यङ्कुशाख्यां पदे धरः श्रुत्वादरेण सन्तुष्टान् भक्तान् ध्वजवदुच्छ्रितान् करोमीति ज्ञापनाय ध्वजरेखां पदे धरः अभग्नीरनभोऽहं कृन्महत्तत्त्वगुणत्रयैः
क्रमाद्दशगुणैरण्डमावृतं परमाद्भुतं यन्नखाग्रद्विनिर्भिन्नं त्वत्पादं को नु वर्णयेत् शेषो महत्तपस्तप्त्वा त्वामाराध्य जगत्पतिं त्वत्प्रसादान्महाभाग्यं यद्यप्यापसुदुर्लभं शय्यासनं पादुके च ह्यातपत्रमभूत्तव तत्सुखं तु रमा दृष्ट्वा मेने शेषैकभाजनम् अहमेवानुभोक्ष्यामि मत्पतेरङ्गजं सुखम् आतपत्रेण यत्प्राप्यं पादुकाभ्यां च यत्सुखं सर्वं भाग्यं ममैव स्यादिति वक्षः स्थितापि सा वैकुण्ठादिषु लोकेषु चतुर्दशसु वै तथा ब्रह्माण्डान्तर्बहिश्चापि सर्वहृत्कमलेष्वपि संस्थितो भगवान् यत्र वसेऽहं तत्र तत्र हि क्रीडावनमभून्मन्दवायुगन्धादिरञ्जितं मल्लिकाकेतकी जाति चम्पका कुसुमान्वितं खर्जूरपनसद्राक्षा कदली नारिकेळकैः बदरी मातुलङ्गैश्च कपित्थैश्चूतदाडिमैः जम्बूजम्बीरक्रमुकप्रमुखैः फलदायकैः पारिजातैः कल्पवृक्षैरत्यन्तफलदायकैः श्रीचन्दनेक्षुमन्दारैः सङ्कुलं मधुकादिभिः तस्मिन् सरः स्वच्छनीरं स्वर्णसोपानमण्डितं नवरत्नाभकमलैः सुवर्णाभकुशेशयैः पीतवर्णैरुत्पलैश्च रक्तनीलोत्पलाञ्चितं मीनकच्छपहंसाढ्यं मत्तषट्पदनादितं तत्र रत्नमयं क्रीडामण्डपञ्चाभवद्रमा दिव्यरत्नमयं तेजः पुञ्जपीठमभून्मुदा तत्र त्वामर्चयन्त्यम्बा षोडशैरुपचारकैः पायसान्नं व्यञ्जनादिपञ्चभक्ष्यामृतानि च नूतनानि पवित्राणि नानारुचिफलानि च आर्द्रकादीनि मूलानि स्वादूदं स्वर्णपात्रके नित्यतृप्तायार्पयन्ति पूर्णकामाय चादरात् ईराङ्कसर्वसाराय सर्वसारात्मिका स्वयम् अथात्मानं कल्पयन्ति डोलामञ्चं मनोहरं सुवर्णशृङ्खलालम्बं सुविशालं सुलक्षणं प्रवाळपादसंयुक्तं सुवज्रफलकैर्वृतं ओतप्रोतैः स्वर्णपटैः माणिक्यस्तबकावृतं जाम्बूनदवितानाढ्यं मुक्तास्तबकरं जितं भूरूपाभूत् स्वयं शय्या श्रीरूपा सोपबर्हणं दुर्गाभूत्पादसेवार्थं ताम्बूलं भोगसाधनं सुवर्णदण्डव्यजनं विद्युदाभेषु चामरे वैडूर्यस्तबकच्छत्रं पादुके रत्नपीठके सर्वराजोपचाराणि राजचिह्नानि यानि च सर्वाण्यभूद्रमादेवी देवायानन्ततेजसे भोग्यवस्तुस्वरूपेण तव सेवाभिलाषिणी महानन्दाम्बुधौ मग्ना रमते सा रमा त्वया रमसे रमयैव त्वं वैकुण्ठादिषु धामसु प्रत्येकावरणस्थैश्च मूर्तिभिर्ब्रह्मपूर्वकैः त्रिदशैर्दशदिक्पालैः सेवितः परमासने श्रीनिवासरमानाथ त्वन्नाभ्यज्ये चतुर्मुखम् गिरीशमन्तःकरणे ह्यङ्गेष्विन्द्रादिदेवताः
ऋष्यादींश्च यथावत्त्वं सर्वजीवांश्चतुर्विधान् सृष्ट्वा तेष्वन्तराविश्य बहिः स्थित्वासि पालकः अत्यन्तभिन्नस्तैः सर्वैः पृथक् जीवजडात्मकैः पारतन्त्र्यादिदोषोज्झः स्वातन्त्र्यादिगुणोर्जितः निरपेक्षो नित्यतृप्तः पूर्णकामस्त्वमार्द्रहृत् सत्यकृत्सत्यसङ्कल्पो मा ब्रह्मेशेन्द्रवन्दितः सर्वेषां प्रेरकस्त्वं हि मुक्तामुक्तनियामकः अघट्यघटने शक्तो ह्यगण्यगुणमण्डितः अचिन्त्याश्चर्यचर्यस्त्वं ब्रह्माण्डान्तर्बहिः स्थितः अणोरणीयान् महतो महीयान् सर्वगो समः सर्वाधारः सर्वसाक्षी सर्वापेक्ष्योऽतिसुन्दरः सर्वोत्तमश्च सर्वज्ञः सर्वस्वामी च सर्वदः सर्वशक्तो ज्ञेयचर्यो व्यक्तो व्यक्तः सनातनः शेषो शेषश्च निर्लिप्तो ब्रह्मण्यः शाश्वतः शुभः चतुर्वर्गैः सदाहीनः चतुर्धर्मप्रदर्शकः चतुःपुमर्थदाता च चतुर्मोक्षप्रदश्रुतः अथोक्षजो प्राकृतस्त्वमनन्तमहिमा तव मूलरूपी ह्यनन्तस्त्वमवतारास्तथा विधाः नामधेयान्यनन्तानि ज्ञानानन्दादयो गुणाः अनन्तवेदवेद्यस्त्यैः अवेद्योऽनन्तसौख्यदः अहो भाग्यमहो भाग्यं रमेश त्वत्पदाम्बुजे निविष्टमनसां सौख्यमिहामुत्राभिवर्धते तव प्रसादलेशस्य लेशलेशातिलेशतः लवमात्रं यैस्तु लब्धं तैरलभ्यं न किञ्चन चरित्राण्यतिचित्राणि महान्ति सुबहून्यपि तव नानावतारेषु दर्शयस्यनुवर्तिनां कीटोऽपि त्वद्दयालेशात् साम्राज्यमनुभुक्तवान् त्वत्पादपद्मसम्पर्कलेशलेशातिलेशतः दृशद्दिव्याङ्गनाबुद्धि चेतनानां तु किं ब्रुवे अत एवार्जुने सूतो बलेश्च द्वारपोऽप्यभूः इन्द्रे त्वं दयया चेलां बलिं याचितवानसि गजेन्द्ररक्षणे दूतान् द्वारपान् वाप्यनादिशन् अन्वधावः स्वयं शीघ्रं क्षुद्रनक्रमुमुक्षया वैकुण्ठं वा परित्यक्ष्ये न भक्तांस्त्यक्तुमुत्सहे मेति प्रिया हि मद्भक्ता इति सङ्कल्पवानसि कामधेनुः कल्पवृक्षः चिन्तामणिरिति त्रयं वेङ्कटेशत्वमेवासि शेषागे सर्वदा नतः ददाति कामानन्नादीन् मणिर्धेनुश्च पादपः न चापवर्गं स्वर्गं वा तेषां शक्तिश्च तादृशी यदि त्वं सुप्रसन्नोऽसि सर्वार्थान् सम्प्रदास्यसि जात्यन्धानां च चक्षुंषि रातित्वन्मूर्तिदर्शनं बधिराणां च श्रोत्राणि त्वत्कथाश्रवणं परं जडं मूकं च वाचालं करोष्यध्ययनान्वितं मन्दबुद्धिं प्राज्ञतमं साङ्ख्ययोगसमाधिगम् अकरस्य करौ दत्त्वा करोषि तव पूजकम् अपदस्य पदे दत्त्वा त्वत्तीर्थक्षेत्रगामिनम् यद्यद्दुःखं भवेद्भक्ते तत्तत्सद्यो हरिष्यसि
कुब्जत्वं कुष्ठतां नानारोगानप्याभिचारिकान् हृत्वा ददास्यङ्गदार्ढ्यं सौन्दर्यं त्वद्दयाद्भुता श्रीनिवास बहूक्त्या किं भक्तसर्वार्तिनाशने सर्वार्थपूरणे चापि त्वत्समोण्डेन कुत्रचित् प्रसन्नो नीलमेघस्त्वं श्रीभूविद्युत्समन्वितः हृद्व्योमगस्त्रितापघ्नो भक्तसर्वेष्टवार्षुकः अभीष्टाष्टमवाराशौ निमज्योन्मज्जितं निजम् आनन्दाष्टमसुद्वीपे संस्थापयसि चादरात् सर्वसौख्यमिहामुत्रा स्वर्मुक्त्यानन्दवर्धनः इति द्वितीयोऽध्यायः। अथ भगवतः नानावतारवर्णनप्रकारः। देवशर्मोवाच अनन्तवेदसंवेद्या लक्ष्मीनाथाण्डकारणा ज्ञानानन्दैश्वर्यपूर्णा नमस्ते करुणाकरा नक्षत्राणि च गण्यन्ते पांसवश्चक्षणादयः त्वद्वीर्याणि न गण्यन्ते ब्रह्मणा रमयापि वा तथापि ते भक्तदासदासदासो यथामति स्तौमि त्वां वेङ्कटाधीश त्वद्भक्तः प्रेरितस्त्वया श्रीवेङ्कटेश मत्स्वामिन् ज्ञानानन्ददयानिधे भक्तवत्सलभो विश्वकुटुम्बिन्नधुना वमां सत्येशं सत्यसङ्कल्पं सत्यं सत्यव्रतं हरिं सत्यचर्यं सत्ययोनिं सत्यशीर्षमहं भजे श्रवणात् सर्वपापघ्नं मननात् पुण्यवर्धनं स्वध्यानात् सिद्धिदं विष्णुं प्रेक्षणान् मोक्षदं भजे श्रीवेङ्कटेशं लक्ष्मीशम् अनिष्टघ्नमभीष्टदं चतुर्मुखेरतनयं श्रीनिवासं भजे निशम् यदपाङ्गलवेनैव ब्रह्माद्याः स्वपदं ययुः महाराजाधिराजानं श्रीनिवासं भजे निशम् अनन्तवेदसंवेद्यं निर्दोषं गुणसागरम् अतीन्द्रियं नित्यमुक्तं श्रीनिवासं भजे निशम् स्मरणात् सर्वपापघ्नं स्तवनादिष्टवर्षिणं दर्शनान्मुक्तिदं चेशं श्रीनिवासं भजे निशम् अशेषशयनं शेषशयनं शेषशायिनं शेषाद्रीशमशेषं च श्रीनिवासं भजे निशम् भक्तानुग्राहकं विष्णुं सुशान्तं गरुडध्वजं प्रसन्नवक्त्रनयनं श्रीनिवासं भजे निशम् भक्तभक्तिसुपाशेन बद्धसत्पादपङ्कजं सनकादिध्यानगम्यं श्रीनिवासं भजे निशम् गङ्गादितीर्थजनकपादपद्मं सुतारकं शङ्खचक्राभयवरं श्रीनिवासं भजे निशम् सुवर्णमुखितीरस्थं सुवर्णेड्यं सुवर्णदं सुवर्णाभं सुवर्णाङ्गं श्रीनिवासं भजे निशम् श्रीवत्सवक्षसं श्रीशं श्रीलोलं श्रीकरग्रहं श्रीमन्तं श्रीनिधिं श्रीड्यं श्रीनिवासं भजे निशम् वैकुण्ठवासं वैकुण्ठत्यागं वैकुण्ठसोदरं वैकुण्ठदं विकुण्ठाजं श्रीनिवासं भजे निशम् वेदोद्धारं मत्स्यरूपं स्वच्छाकारं यदृच्छया सत्यव्रतोद्धरं सत्यं श्रीनिवासं भजे निशम् महागाधजलाधारं कच्छपं मन्दरोद्धरं सुन्दराङ्गं च गोविन्दं
श्रीनिवासं भजे निशं वरं श्वेतावराहाख्यं संहरं धरणीधरं स्वदंष्ट्राभ्यां धरोद्धारं श्रीनिवासं भजे निशं प्रह्लादाह्लादकं लक्ष्मी नृसिंहं भक्तवत्सलं दैत्यमत्तेभदमनं श्रीनिवासं भजे निशं वामनं वामनं पूर्णकामं भामनमाणवं मायिनं बलिसम्मोहं श्रीनिवासं भजे निशं चन्द्राननं कुन्ददन्तं पुराजघ्नं कुठारिणं सुकुमारं भृगुरुषेः श्रीनिवासं भजे निशं श्रीरामं दशदिग्व्याप्तं दशेन्द्रियनियामकं दशास्यघ्नं दाशरथिं श्रीनिवासं भजे निशं गोवर्धनोद्धरं बालं वासुदेवं यदूत्तमं देवकीतनयं कृष्णं श्रीनिवासं भजे निशं नन्दनन्दनमानन्दम् इन्द्रनीलं निरञ्जनं श्रीयशोदायशोदं च श्रीनिवासं भजे निशं गोवृन्दावनगं वृन्दावनगं गोकुलाधिपम् उरुगायं जगन्मोहं श्रीनिवासं भजे निशं पारिजातहरं पापहरं गोपीमनोहरं गोपीवस्त्रहरं गोपं श्रीनिवासं भजे निशं कंसान्तकं शंसनीयं संशान्तं संसृतिच्छिदं संशयच्छेदि संवेद्यं श्रीनिवासं भजे निशं कृष्णापतिं कृष्णगुरुं कृष्णामित्रमभीष्टदं कृष्णात्मकं कृष्णसखं श्रीनिवासं भजे निशं कृष्णाहिमर्दनं गोपैः कृष्णोपवनलोलुपं कृष्णातातं महोत्कृष्टं श्रीनिवासं भजे निशं बुद्धं सुबोधं दुर्बोधं बोधात्मनं बुधप्रियं विबुधेशं बुधैर्बोध्यं श्रीनिवासं भजे निशं कल्किनं तुरगारूढं कलिकल्मषनाशनं कल्याणदं कलिघ्नं च श्रीनिवासं भजे निशं हरिं हंसं कृष्णं नरहरिमनन्तं मधुरिपुं ऋषिकेशं यज्ञं कपिलमृषभं वाजिवदनं नरं व्यासं नारायणमनघमात्मानममृतं दत्तं धन्वन्तरिं पुरुषमितरासूनुमजितम् अनन्तरूपं स्वमनन्तचिर्यम् अनन्तवेदैरनुवर्णनीयम् अनन्तनामानमनन्तदेवम् अनन्तकल्याणगुणाभिरामम् अनन्तशक्तीशमनन्तविक्रमं ह्यनन्तदेहे च शयानमीश्वरम् अनन्तसौभाग्यमनन्तनेत्रकम् अनन्तपादादिमनन्तसौख्यदम् असुराचलौघहरचक्रधरं दुरिताचलौघहरवज्रधरं करुणाचलौघभरचित्तवरं कनकाचलौघधरपद्मकरं भुवनेषु वेङ्कटेश बहुपुरुषार्थदाननिपुणोऽसि नो चेद्व्यक्ततया त्वं बहून्नतस्थाने कुतो वससि गुणौघैरपारं स्फुरद्रत्नहारं स्मरद्दोषहारं स्वभक्तेष्टपूरं भजे वेङ्कटेशं फणीशाद्रिवासं सदा मन्दहासं श्रिया सद्विलासं वेङ्कटेशचरणे तव वन्दे सर्वतीर्थशरणे शरणे मे मा विधीर शिववीश फणीशेन्द्रार्कसोमहुतभुङ्मुखवन्द्ये श्रीनिवासचरणे तव वन्दे लोकपावनसुकुङ्कुमवर्णे श्रीप्रदे किल सुरर्षिनराणां श्रीरुगादिनिगमागमवेद्ये भजे भजकसौख्यदं निजकटाक्षसम्प्रेक्षणम् परात्परतरं धरं दरमरिं गदामम्बुजं चतुर्भुजमथोक्षजं कमलजेशपूर्वार्चितं
वरोद्धतखलान् बहून् बहुजवेन संहारिणम् अज्ञानसागरसमुत्तरणे प्रशस्तम् सुज्ञानसेतुरचने निपुणं बुधेढ्यम् लक्ष्मीपतिं सुरवरार्चितवेङ्कटेशम् दारिद्र्यपूर्वदुरितौघनिशाचरघ्नम् लक्ष्मीनाथं कमलनयनं हारकेयूरभूषम् अण्डव्याप्तं बहुगुणभरं दोषदूरं दयाब्धिम् स्वानां तापत्रयहरमजं निर्विशेषं विशेषम् लोकातीतं पुरुषमतुलं भावयामीष्टदेवम् श्रीमद्वेङ्कटनाथपादजनिता गङ्गा जगत्पावने यस्यापाङ्गनिरीक्षणं विधि भवेन्द्रार्कादिसर्वेष्टदम् यन्नामस्मरणं महाघहरणं स्वर्ग्यं च मोक्षप्रदम् यत्पादाम्बुजयुग्मसेवनरतो ब्रह्मादिभिः पूज्यते सृष्ट्याद्यत्यन्तदूरं निगमनिचयसंवेद्यमाहात्म्यपूर्णम् सर्वेषामादिमित्रं रविशशिनयनं पूर्णकारुण्यदेहम् निर्वाणं निष्प्रपञ्चं निरवधिकसमाम्नाय सङ्गैरसङ्गैः गीर्वाणाद्यैरजस्रं स्तुतिनतिनियमैकान्तभक्त्यादिपूज्यम् किङ्करशङ्कर बहुकरुणा तव बहुचरितं चतुर्दश भुवनेषु ज्ञापयसि तव भक्तवर्गेभ्यः फणिशुकपैलनारदप्रमुखैः वेङ्कटेशमनुसृत्य य आस्ते तस्य भूरि सुभगं दशदिक्षु ऐहिकं त्रिदिवसौख्यमतुल्यं मोक्षमाशु लभते गुणसाम्यम् श्रीनिवासमपहाति मदान्धः तस्य दुःखमसमं दशदिक्षु ऐहिकं नरकरौरवकुम्भीपाक वह्निमहदन्धतमांसे विपद्घ्नं सुभदोद्धारं भक्तानां वशवर्तिनं लोकपूज्यं रमारामं भजेऽहं प्रतिजन्मसु भक्तौघानुग्रहार्थाय त्यक्त्वा वैकुण्ठमुत्तमम् धरण्यामवतीर्णोऽसि वरेण्यो वरदोर्चितः अत्यल्पमात्रं परवस्तुलोके नैवापहार्यं किल सत्यसन्धः जनैरनेकैः बहुजन्मयत्नैः आयाससाध्यं बहुपापसञ्चयम् हरस्य शेषं स्मृतिमात्रतस्त्वं गोगोचरो दृष्टिपथाद्यगोचरः विलक्षणं स्थावरजङ्गमात्मकं पश्ये बहूपायविशारदं त्वां तव रूपाण्यनन्तानि चरित्राणि तथैव च स्मरतां भक्तिपूर्वं तु महाविभवदानि च इहामुत्रातुल्यसौख्यप्रदानि महतामपि अल्पानां किमु वक्तव्यं स्वरूपोद्धारकाणि च प्रपद्ये पुण्डरीकाक्षमीशं भक्तानुकम्पिनं लोकोत्तरं लोकनाथं परात्परतरं विभुम् पुण्यात्त्वद्दयया लब्धं विशेषादकुतो भयम् भगवन्तं विश्ववन्द्यं भूतभव्यभवत्प्रभुं यतो भूतानि जायन्ते येन सर्वमिदं ततं येन जातानि जीवन्ति यं प्राप्स्यन्ति महालये दीपविद्युत्तारकाग्निचन्द्रसूर्यातिदीप्तिमान् योगायोगैर्योग्ययोगैः दृश्यो दृश्यः श्रुतो श्रुतः इति तृतीयोऽध्यायः। अथ भगवतः विश्वरूपादिवर्णनम्। देवशर्मोवाच श्रीवेङ्कटेशमत्स्वामिन् प्रणतार्तिप्रणाशना ज्ञानानन्ददयापूर्णा विज्ञापनमिदं शृणु
यन्मुखं ब्रह्मजनकं यद्बाहू क्षत्रकारणे यदूरुभ्यां वैश्यकुलं पादाभ्यां सेवकोऽभवत् शिरसोऽद्यौरभूद्यस्य सहस्रांशुश्च नेत्रजः मुखात् पुरन्दरोऽग्निश्च दिग्देवाः श्रोत्रतोऽभवन् शीतांशुर्मनसो जातः प्राणाद्वायुरजायत अन्तरिक्षं नाभितोऽभूत् पद्भ्यां भूमिरजायत यत्कोमलां गैरभवन् भुवनानि चतुर्दश कोमलेनाभिकमले ब्रह्माण्डं ब्रह्मधिष्ठितम् श्रियः पते कोऽपि जयेन्न मायां यया जनो मुह्यति वेदनार्थं तं निर्जितात्मानमनन्तमायिनं मायापहं त्वां शरणं प्रपद्ये नमो तर्क्याय तर्क्याय सगुणाय गुणाय च नमोऽनन्तायान्तकाय वेद्या वेद्यस्वरूपिणे सिद्धिप्रदस्त्वं किल देववर्यत्वत्प्रेरितोऽहं तव पादमाप्तः त्वत्पादभक्तो बहिरन्तरात्मन् किमस्ति विज्ञाप्यमशेषसाक्षिणः सुखं नृपालाः सुरदेवमुख्याः ब्रह्मादयस्ते पदपद्मसंश्रिताः त्वत्किङ्करास्तेऽपि पृथक् विभाविताः कुरुष्व शम्भो ऋषिदेवमित्रा उत्पत्यध्वन्यशरण उरुक्लेशदुर्गान्तकोऽग्रव्याशाकृष्टे विषयमृगतृष्णात्मगेहोरुभारः द्वन्द्वस्वभ्रे खलमृगभये शोकदावेज्ञसार्थः पादौ शस्तौ शरणदकदा यामि कामोपसृष्टः भवाब्धितारं कटिवर्तिहस्तं स्वर्णाम्बरं रत्नकिरीटकुण्डलम् आलम्बिसूत्रोत्तममाल्यभूषितं नमाम्यहं वेङ्कटशैलनायकम् जाम्बूनदाभं गुणिभिर्वरेण्यं वक्षस्थले दक्षकुचोर्ध्वभागे श्रवत्सलक्ष्माङ्कितदिव्यरूपं श्रीवेङ्कटाधीशमहं प्रपद्ये संस्थितं सुविमानान्तर्विरिञ्चाद्यैश्च सेवितं चामरैर्व्यजनैश्छत्रैः शरदिन्दुमुखं भजे भक्तानुकम्पी गरुडध्वजस्तत्स्कन्धं समारुह्य किरीटकुण्डली पीताम्बरश्चारुसुमन्दहासः श्रीकौस्तुभश्चक्रवराभयाङ्कितः सजयो विजयश्चैव दृश्यो दृश्यः श्रुतो श्रुतः सम्भाषणो भाषणश्च वाच्यो वाच्यो वृषो वृषः त्वत्पादपद्मयुगलं श्रेयो निस्सक्तमानसाः विसृज्योभयतः सङ्गं ब्रह्मद्याः समुपासते माहात्म्यं केन सन्दृश्यं रमाया रमणस्य ते यत्किञ्चिद्द्रष्टुमिच्छामि मायिनो मायिनः शुभम् सर्वप्राणिहृदावासं वासुदेवं जगद्धितं शरण्याग्रं देवदेवं प्रधानपुरुषं भजे नमो व्यक्ताय सूक्ष्माय परात्परतराय च जगत्कारणकर्त्रे च साक्षिणे क्षयमूर्तये नमस्ते वासुदेवाय नमः सङ्कर्षणाय च प्रद्युम्नाय निरुद्धाय योगिहृत्पद्मवासिने पञ्चभूतविसृष्टाय पञ्चमात्रात्मकाय च ज्ञानकर्मेन्द्रियेशाय हृषीकेशाय ते नमः विष्णवे वैष्णवेशाय जिष्णवे जयदायिने इष्टप्रदाय चेष्टाय कृष्णायोत्कृष्टकर्मणे क्षराक्षरोत्तमायाथ स्वक्षरेशाक्षराय च कुक्षिस्थपक्षिसङ्घाय क्षयाक्षयकराय ते नमो भवाय भावाय धीराय परमेष्ठिने
वीराय वीरवपुषे ऋषये परमात्मने नमो नारायणायाथ साधारणधराय च नमः समर्हणार्हाय धरणीधररूपिणे अर्च्यार्च्यायाच्युतायापि वन्द्यावन्द्यपदाय च हिरण्यगर्भगर्भाय नमः शिवशिवाय च स्कन्दाय शिपिविष्टाय सच्चिदानन्दरूपिणे कर्मज्ञाननिरूप्याय श्रुतिस्मृत्यालयाय ते यमाय नियमायाथ दानव्रतकराय च तपस्विने च तप्याय तापत्रयहराय च यज्ञाय विश्वाय सुमङ्गलाय सुतीर्थपादाय सुतारकाय प्रपन्नलोकानुगुणाय शम्भवे शुद्धाय शश्वद्गुणवर्ष्मणे नमः कर्मिणे कर्मलिप्ताय ज्ञानाय ज्ञानदायिने नित्यमुक्ताय हरये नित्यमुक्तिप्रदायिने शुद्धं वपुः परमयोगमतुल्यसौख्यं भूमिन्द्युलोकमुत तत्त्वमतिं सुभक्तिं वैराग्यमन्यसुगुणान् भजकेषु दानशीलं दयोदयमहं शरणं प्रपद्ये सुलभं दुर्लभं वन्दे भगवन्तं सनातनं सदसत्क्षेत्रगं विष्णुं मूर्तामूर्तं शुभाशुभं गोविन्दं गोगणातीतं कल्मषघ्नमकल्मषं प्रतिकल्पे कल्पकल्पतरुं सर्वार्थकल्पकं दुष्टभावः प्रमत्तो वा नामाद्युच्चारको हि यः ब्रह्महत्यादिपापानि दहत्येव न चान्यथा अज्ञानादथवा दम्भात् पुण्यश्लोकस्य नामते यो वदेत्तानि नश्यन्ति तूलराशिर्यथा नलात् क्षुधितो दुःखितः श्रान्तः त्वन्नाम यदि संस्मरेत् तस्य दुःखानि सर्वाणि नश्यन्ति क्षणमात्रतः सर्वाण्यशुभजातानि दुरितौघानि यानि च तानि सर्वाणि लभते मत्तस्त्वं विस्मृतो यदि न तीर्थयात्रा न च दानयज्ञौ व्रतं तपो नार्चनमन्यदैवं यत्श्रीनिवासस्य च नामकीर्तनं तदेव सर्वार्थसुवृष्टिकारणम् यात्रा यज्ञा व्रता धर्मा दानान्यन्यान्यसंख्यया तव नाम स्मृतेर्भक्त्या कलां नार्हन्ति षोडशीम् अहो भाग्यं विष्णुनामानुवर्तिनां तेषां दूरो याम्यलोकः स्वर्गो मोक्षश्च तत्फलम् माहात्म्यं विष्णुनाम्नो हि वर्णितुं केन शक्यते अजामिळो मृत्युपाशात् मुक्तो वैकुण्ठगो यतः अयमेव महाधर्मो नराणां तारकस्मृतः विष्णौ सदा भक्तियोगः तन्नामग्रहणादिभिः नैको जामिळ एव पापजलधिं सन्तीर्णवान्नामतः प्रह्लादोऽपि गजेन्द्रपूर्वबहवो दुःखाम्बुधेस्तारिताः यन्नामस्मरणामृताम्बुधिनिमग्नोऽद्यापि गौरीपतिः यद्याने निरताः प्रजापतिमुखाः प्राप्ता महावैभवम् यन्नामते सर्वजगद्दुरन्तदुष्कर्मशैलांश्च बहून् भिनत्ति स सर्वशक्ते स हि विश्वरूप प्रसीद मामनिरुक्तात्मशक्ते अनुग्रहार्थं भजतां पदाब्जम् अनामरूपस्त्वगुणो ह्यजन्म नामानि रूपाणि गुणान् क्रियाश्च जन्मानि गृह्णासि समां प्रसीद जन्मादिभिर्जने मोहानुग्रहावधिकारतः करोषि साम्प्रतं भूयोऽनुग्रहस्तु भवेन्मयि
दयापाङ्गलवो भूयादिहामुत्रेष्टवर्षणः अन्यथा नात्र सन्देह इति चित्ते सुनिश्चितम्। ॐ नमो वेङ्कटेशाय पुरुषाय महात्मने महानुभावाय महामायिने मेयकर्मणे नाम्नैव भाव्यं खलु सर्वरक्षणं मायाविनो विश्वकुटुम्बिनस्ते स्थलेषु दुर्गेषु जलेषु खेषु गर्भेष्वरण्येषु च कैतवेषु महाविपत्सु त्वन्नाम स्मरणे तद्विनाशनम् बहुसम्पत्सु ते नाम विस्मृतौ तद्विनाशनम् तस्मात् त्वन्नामसक्तोऽहं सर्वदा त्वदनुग्रहात् त्वत्प्रेरितस्त्वदीयत्वात् मत्पुण्यं त्वद्दयाबलात् न कदाचिद्भयं मेऽस्ति दिव्यनामरतो यतः तथापि ते कृपापाङ्गा लेशलेशोऽस्तु मय्यहो। श्रीशचित्रं चरित्रं ते न जाने बहुदुष्कृतिः सर्वज्ञमेकदा किं वा वदे त्वां कृपयावमां नाम्ना महाघौघहानिः तेन देहः हृदो शुचिः तं दृष्ट्वा प्रीयसे विष्णो ततः सत्कर्मसङ्ग्रहः कर्मणा ज्ञानसिद्धिश्च तेन प्रीतिस्तवाद्भुता अपरोक्षमगर्भश्च मुक्तिरानन्दवर्धनम् गोदानकन्यादानादि पृथिवीरेणुसङ्ख्यया दुर्भिक्षे जाह्नवीतीरे प्रत्यहं कोटिभोजनम् त्वन्नामस्मरणे तुल्यं नाम माहात्म्यमीदृशम् तस्मान्नामस्मृतिः शुद्धा सुलभा पुरुषार्थदा लोकोत्तरस्त्वयं मार्गः प्रजानाम कुतो भयः यत्र भक्तिवशाद्विष्णोः नाम स्मृतिपरायणाः येनैकदा विष्णुपदाब्जयुग्मे समर्पितं चित्तमनन्यबुद्ध्या यमोऽपि तद्दूतगणाः सपाशाः पश्यन्त्यघौघाश्रयमप्यहो नहि इति चतुर्थोऽध्यायः। अथ देवशर्माणां प्रति स्तुतिप्रसन्न श्रीनिवासकृत वरप्रदानादिवर्णनम्। देवशर्मोवाच सर्वलोकजननी कमलाया देशकालवितता रमणीते सातिमृद्वतसिका कुसुमाभोत्सङ्गगापि तव हृत्कमलस्था ब्रह्मशङ्करपदार्पणदक्षा सर्वलोकशुभदाद्रवचित्ता यत्कटाक्षलवमात्रपदस्थाः प्रार्थयन्त्यज शिवेन्द्रमुखा हि भारती प्रमुखसुन्दरयोषिद्गणमतीतबहुसुन्दररूपाम् आलिलिङ्गसि चतुष्करपद्मैः मन्दहासवदनां सरसार्धम् नित्यमुक्ता दोषदूरा त्वदूनाधिकसद्गुणा त्वत्पादपूजने नित्यं बद्धकङ्कणभूषिता अभीष्टदाने भक्तानां कल्पवृक्षायिता रमा चिन्तामणिकामधेनु करुणासागरायिता लक्ष्मीः पुरस्तात् पश्चाच्च दक्षिणोत्तरतश्च या ऊर्ध्वाधरादिभागस्था जगत्सृजति पातिः गुणैस्तथा प्रसवितृवरणीयगुणोर्जिता प्रकाशमतिमूर्तिश्च ध्येया बुद्धिप्रचोदिका दुरन्ना दुर्ग्रहत्वाच्च सातकादुपपातकात् स्वगायकत्राणदक्षा गायत्रीत्युदिता रमा सवितुर्द्योतकत्वाच्च भक्तेष्टप्रसवे रता चराचरप्रसविता सावित्री कमला स्मृता वागीशत्वात् त्वचोदानात्
कीर्तिता च सरस्वती कान्तिरत्यादिदानात् सा भारतीत्यादिनामिका गुणपूर्णत्वयोगेन ब्रह्म ब्रह्मवशे स्थिता ब्रह्माण्डान्तर्बहिर्व्याप्ता स्थूला सूक्ष्मा च मध्यमा कर्मणां गुणरूपाणां सर्वेषां च नियामिका यद्दयापाङ्गलेशेन त्वैहिकीः सर्वसम्पदः स्वर्विरक्तीश सद्भक्ति ज्ञप्तिमुक्तिर्व्रजन्तिः लोकातीता लोकपूज्य तवात्यन्तप्रिया मता सर्वशक्ता सर्वसुखा सर्वलक्षणसंयुता अनेकगुणसम्पूर्णा पूर्णकामा च सर्वदा अप्रमेयप्रमेयापि समस्तपुरुषार्थदा महदैश्वर्यसौभाग्य तथापि त्वानुवर्तिने स्मरति ध्यायति स्तौति नमत्यर्चति पश्यति तपति त्वां जपति च सेवते त्वां प्रतीक्षते नित्या वियोगिनी नम्रा सम्प्रार्थयति सर्वदा किमुतान्येऽल्पजीवाश्च मादृशा वृत्तिवर्जिताः दरिद्रा बन्धुरहिता अनाथा जीवनार्थिनः तेषां त्वत्प्रार्थनाकाङ्क्षा नाश्चर्यं भुवनत्रये श्रीवेङ्कटेश मत्स्वामिन् ज्ञानानन्ददयानिधे शरणागतसन्त्राणा वरणाभीष्टवर्षणा श्रीशते रूपकर्माणि ब्रह्मरुद्राहिपादिभिः अगण्यानि ह्यवेद्यानि ह्यचिन्त्यात्यद्भुतानि च एवं पूर्णे त्वन्महिम्नि नाहं शक्तोऽस्मि वर्णने कश्चाहं का च मे शक्तिः किमिति स्तौमि मन्दधीः अलसोऽहमहङ्कारी चाज्ञो मूर्खः शठः खलः ज्ञानभक्त्यादिहीनश्च कामक्रोधादिपूरितः मनोजयादिहीनश्च सदा विषयलम्पटः पांसूनां वृष्टिबिन्दूनां मद्दोषाणां मितिर्नहि गुणास्त्वयि यथा पूर्णाः दोषाः पूर्णास्तथा मयि अलसत्वादहङ्कारात् अज्ञानाल्लोभतो मया दम्भात् प्रमादात् दाक्षिण्यात् स्वभावात् सङ्गतः कृतान् अपारानपराधान् मेह्य गणेयान् क्षमस्व माम् पिता माता गुरुर्भ्राता सखा बन्धुस्त्वमेव मे विद्या सत्कर्म वित्तञ्च पुरः पृष्ठे च पार्श्वयोः मूर्ध्नि हृत्कमले मेऽन्तर्बहिर्जन्मनि जन्मनि कुलस्वामीष्टदेवो नो वृतः पितृपितामहैः सर्वं त्वमेव लक्ष्मीश न जाने त्वां विना परं दुस्मृतिं हर दूरान्मे विस्मृतिं ते विलोपय त्वत्स्मृतिं सम्प्रदेह्यद्य त्वत्समो नास्ति मे प्रियः त्वन्मनास्त्वद्गतप्राणः त्वत्पादाम्बुजसंश्रितः तव भक्तोऽस्मि दासोऽस्मि शिष्यः पुत्रोऽस्मि केवलं भर्ता त्वमेव विश्वस्य स्मरामि त्वामहर्निशम् श्रीहरिर्मम हृत्पद्मा कर्णिकास्थोति सुन्दरः पद्मासनसमासीन इन्द्रनीलसमद्युतिः कञ्जकोमलपादाब्जः कुङ्कुमाधिकवर्णवान् वज्राङ्कुशध्वजाब्जाङ्का पादाब्जनखरक्तवान् वणन्नूपुरसन्नाद वलयाढ्यपदाम्बुजः अतसी पुष्पसङ्काश तेजः पुञ्जोरुरञ्जितः नितम्बे पीतवसनस्वर्णकाञ्च्यं चितोच्युतः विरिञ्चाधारसौवर्णा
गम्भीराब्जाभनाभिकः ब्रह्माण्डगूहकं मृदुश्लक्ष्णरेखात्रयोदरः धर्मस्तनो धर्मपृष्ठः श्लक्ष्णसूक्ष्मतनूरुहः श्रीवत्साङ्कः कौस्तुभादि वैजयन्ती हृदम्बुजः उन्नतांसो जानुलम्बी बाह्वभीतिवरप्रदः कुङ्कुमाङ्के करतले शङ्खचक्रसुलक्षणः किङ्किणीकङ्कणलसद्वलयाङ्गदभूषितः कम्बुग्रीवः सुबिम्बोष्ठः कुन्दकुड्मलदन्तवान् आदर्शवदृश्यसूक्ष्म गण्डयुग्मसुमण्डितः सुनासो निमिषः सुभ्रूः करुणापूर्णलोचनः शरत्पूर्णेन्दुवदनो नतनीलसुकुन्तलः अतुल्यतिलकोपेतो रत्नकुण्डलमण्डितः स्फुरद्रत्नकिरीटी च सर्वलक्षणसंयुतः जगद्विलक्षणः श्रीमान् मद्बिम्बो नित्यचित्सुखः सूर्यकोटिप्रतीकाशः चन्द्रकोटिसुशीतलः अनन्तवेदैर्ब्रह्माद्यैः अवेद्यो प्राकृतो हरिः श्रीधराभ्यां समाश्लिष्टो ब्रह्मरुद्रेन्द्रसेवितः पूर्णानन्दज्ञानदयामूर्तिः परममङ्गलः मङ्गलाङ्गो मङ्गलाङ्को भक्तमङ्गलदायकः करुणामृतपूर्णाभ्यां लोचनाभ्यां समीक्षते काचिन्ताम इहामुत्रा सर्वारिष्टं हरत्यसौ त्वत्पादाम्बुजविश्वासः सर्वाभीष्टं ददातिः इति स्मरन्नहोरात्रं त्वामहं शरणं गतः भो स्वामिन् पूर्णकामस्त्वं सम्पूर्णैश्वर्यवानपि स्वप्रयोजनहीनोऽपि मायया बहुरूपवान् लोकोपकरणायैव त्वितराः साध्यकृत्यवान् बह्वद्रिधारणं सेतोरनायासेन कल्पनम् ब्रह्माण्डमद्भुतं स्थूलं क्षणेनोत्पादितं त्वया वहसि त्वमुपायेन बहुसूक्ष्ममृदूदरे एवं महाभारवस्य विश्वकुटुम्बिनः करुणापूर्णसिन्धोः मम त्वदीयस्य सुसूक्ष्मलेश लवात्मकस्योद्धरणं कियत्ते श्रीवेङ्कटेशमत्स्वामिन् ज्ञानानन्ददयानिधे दुःखसागरमग्नं मां स्वीयं नोद्धरसे कुतः श्रीनिवासकृपापूर्णा भक्तपोषणदीक्षिता संसारारण्यपतितं दयया नेक्षसे कुतः भक्तबन्धो दयासिन्धो त्वत्पादाब्जे नमाम्यहम् सूक्तासूक्तमिदं सर्वमपराधं क्षमस्व मे वरं वरद मे देहि भक्तिं त्वत्पादयोः स्मृतिं सदा नामार्थविज्ञानं देहीहामुत्रसौख्यदम् श्रीस्वामितीर्थदुग्धाब्धौ श्वेतद्वीपे सुमण्डपे श्रीभूभ्यां विहरन् विष्णो मुक्तिं भक्ताय देहि मे श्रीसूत उवाच इत्थं स्तुत्वा वेङ्कटेशं रमेशं तूष्णीं भूतो देवशर्मा सुभक्तः भक्तेभ्योऽभीष्टार्थवर्षप्रबुद्धं साष्टाङ्गं तं प्राणमत्स्वेष्टदेवम् अथ स्तोत्रेण सन्तुष्टः श्रीनिवासः सतां गतिः मेघगम्भीरया वाचा वरदानमथाब्रवीत् श्रीभगवानुवाच प्रीतोऽहं ते द्विजश्रेष्ठा मदुपासनकर्मणा
महदैश्वर्यसंसिद्धिकारणं स्तोत्रमुत्तमं कृतवानसि तस्मात् त्वं मा भैष्टात्र परत्र हि मत्प्रियप्राणशिष्यस्य गुरुपादावलम्बिनः विपन्नाशः सम्पदाप्तिः भूयात्ते मदनुग्रहात् मम भक्तस्य ते गेहे स्वर्णवृष्टिर्दिने दिने अयुतायुश्च ते दत्तं पुत्रपौत्रास्त्वदायुषः शतपूरुषपर्यन्तं भुक्त्वा भोगाननेकशः ततो मत्पदमाप्नोषीत्युक्त्वा तूष्णीं बभूवः। श्रीसूत उवाच भोः शौनकाद्या मुनयो निस्सङ्गाश्च तपस्विनः भक्तवश्यो वेङ्कटेशः प्रसन्नो भवति ध्रुवम् यूयं गत्वा वेङ्कटेशं रमेशं नत्वा स्तुत्वा वेदवेद्यं सुभक्त्या भक्तेभ्योऽभीष्टार्थवर्षप्रबुद्धं सम्प्रीणीध्वं तेन वोऽभीष्टसिद्धिः। श्रीवेङ्कटेशस्य कथामृतं त्विदं माहात्म्यसारं सुतपस्विगम्यं श्रीवेङ्कटेशस्य महाप्रियप्रियं लोकोत्तरं देवऋषिप्रियं च समस्तपापौघविनाशकारणं समस्तपुण्यौघसमृद्धिकारणं श्रीवेङ्कटेशस्य पदारविन्दयोः सद्भक्तिवृद्धावसमानकारणम् वक्तुः श्रोतुः पाठकस्य पारायणपरस्य च परात्परो वेङ्कटेशः प्रसन्नो भवति क्षणात् स्तोत्रेणैव हि सन्तुष्टो वेङ्कटेशो रमापतिः यान् यान् कामान् कामयन्ते तांस्तान् मुक्तिं ददाति च इति पञ्चमोऽध्यायः। श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। श्रीवेङ्कटाद्रिनिलयः कमलाकामुकः पुमान् अभङ्गुरविभूतिर्नस्तरङ्गयतु मङ्गलम्। श्रीकृष्णार्पणमस्तु।